ॐ भद्रं कर्णेभिश्रुणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यौ अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः हरिः ॐ अथ सूर्याथर्वाङ्गिरसं व्याख्यास्यामः ब्रह्मा ऋषिः गायत्री छन्दः आदित्यो देवता हंसः सोऽहमग्नि नारायण युक्तं बीजं रुल्लैखा शक्तिः व्यदादि सर्गसंयुक्त कीलकं चतुर्विध पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः षट्स्वरारूढेन बीजेन षडङ्गम् रक्ताम्बुज संस्थितम् सप्ताश्वरथिनम् हिरण्यवर्णम् चतुर्भुजम् पद्मद्वयाभयावरदहस्तम् कालचक्रप्रणेतारम् श्रीसूर्यनारायणम् य एवं वेदं स वै ब्राह्मणः ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सूर्य आत्मा जगतस्तस्तु पश्चात् सूर्यादेव खल्विमानि भूतानि जायन्ते सूर्या आद्यज्ञः पर्जन्यो नमात्मा नमस्ते आदित्य त्वमेव प्रत्यक्षं कर्म कर्तासि त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं विष्णुरसि त्वमेव प्रत्यक्षं रुद्रोऽसि त्वमेव प्रत्यक्षं ऋगसि त्वमेव प्रत्यक्षं यजुरसि त्वमेव प्रत्यक्षं सामासि त्वमेव प्रत्यक्षं अथर्वासि त्वमेव सर्वं छन्दोऽसि आदित्याद्वायुर्जायते आदित्याद्भूमिर्जायते आदित्यादापो जायन्ते आदित्याज्ज्योतिर्जायते आदित्याद्व्योमदिशो जायन्ते आदित्याद्देवा जायन्ते आदित्याद्वेदा जायन्ते आदित्यो वा एष एतन्मण्डलं तपति असावादित्यो ब्रह्मा आदित्यो अन्तःकरणमनोबुद्धिचित्ताहङ्काराः आदित्यो वै व्यानः समानो दानो अपानः प्राणाः आदित्यो वै श्रोत्रत्वक्चक्षुरसनघ्राणाः आदित्यो वै वाक्पाणिपादपायूपस्थाः आदित्यो वै शब्दस्पर्शरूपरसगन्धाः आदित्यो वै वचनादानगमनविसर्गानन्दाः आनन्दमयो विज्ञानमयो विज्ञानघन आदित्यः नमो मित्राय भानवे मृत्यो ओर्मा पाहि भ्राजिष्णवे विश्वहेतवे नमः सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु सूर्ये लयं प्राप्नुवन्ति यः सूर्य सोऽहमेव च चक्षुर्नो देवः सविता चक्षुर्न उत पर्वतः चक्षुर्धाता दधातु नः आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नः सूर्यः प्रचोदयात् सविता पुरस्ता आत् सविता पश्चात्ता आत् सवितोत्तरात्ता आत् सविता धरात्ता आत्
सविता नस्वतु सर्वात्ता आतिगं सवितानं ऊरासतां दीर्घमायुः। ओम इते काक्षरं ब्रह्मा गृणिरिति द्वे अक्षरे ए सूर्य इत्यक्षरद्वयं आदित्य इति त्रिण्यक्षराणि एतस्यैव सूर्यस्याष्टाक्षरो मनुः यः सदा हर हर जपति स वै ब्राह्मणो भवति स वै ब्राह्मणो भवति। सूर्याभिमुखो जप्त्वा महाव्याधी भयात् प्रमुच्यते अलक्ष्मीर्नश्यति अभक्ष भक्षणात् पूतो भवति अगम्यागमनात् पूतो भवति पतित संभाषणात् पूतो भवति असत् संभाषणात् पूतो भवति। मध्याह्ने सूर्याभिमुखः पठेत् सद्योत्पन्न पंच महापातकौ प्रमुच्यते सैषा सावित्री विद्यां न किञ्चिदपि न कस्मैचित् प्रशंसयेत् य एषां महाभागः प्रातः पठति स भाग्यवान् जायते पशुन् विन्दन्ति वेदार्थं लभते त्रिकालम् एतत् जप्त्वा क्रतुशतफलमवाप्नोति हस्तादित्ये जपति स महामृत्युं तरति स महामृत्युं तरति य एवं वेद इत्युपनिषत्। ओम शांति शांति शांति। ओम भद्रं कर्णे विश्रुणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यौ वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः।